श्रीपरमात्मने नमः। श्रीमद्भगवद्गीता 12 श्रीभगवानुवाच एतु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परा अनन्यैनैव योगेन मां ध्यायन्त उपासते तेषाम् अहं समुद्धृता मृत्युसंसारसागरात् भवामि न चिरात् पार्थं मय्यावेशितचेतसाम्। नमो नमः। मम नाम बलराम मंडल। अहम केंद्रीय संस्कृत विश्वविद्यालय श्री रणवीर परिसरे शिक्षाशास्त्र विद्याशाखायाः प्रथमवर्षस्य छात्रस्मि। मम अनुक्रमाङ्कः भवति 10। साम्प्रतिक अस्माकं केंद्रीय संस्कृत विश्वविद्यालये यत् पाठ्यक्रमः भवति तत्र द्वितीयपत्रं भवति अधिगम आकलनम्। तत्रैव प्रथम अन्वइति मध्ये द्वितीय बिंदु भवति अधिगमार्थम आकलनम् अधिगमस्य आकलनम् इत्यनयोः भेद। इदानीम् अहम् अस्मिन् विषये किञ्चित् वक्तुम् इच्छामि। मम मार्गदर्शकः भवति डॉक्टर अनूप कुमार पांडे महोदय। प्रथमतः अधिगमार्थं मूल्यांकनम् इत्युक्ते अधिगमार्थम् आकलनम् इति वक्तुं शक्नुमः। अत्र छात्राणां दक्षतायाः उपरि कोऽपि बलं न दीयते। कोऽपि एक परीक्षामाध्यमेन सर्वेषां छात्राणां मूल्यांकनं करोति। यदा सर्वेषां छात्राणां दक्षताः भिन्नाः भिन्नाः भवन्ति, परन्तु तेषां दक्षतायाः उपरि कोऽपि महत्त्वं न दीयते। यदा छात्राः लेखने दक्षताः भवन्ति, कोऽपि छात्राः प्रयोगकार्ये अपि दक्षताः भवन्ति, परन्तु तत्रैव कोऽपि महत्त्वं नास्ति। केवलमात्रम् एकं परीक्षामाध्यमेन अस्य निर्णयः क्रियते। इदानीम् अहं केचन बिन्दुशः पश्यामः। प्रथमतः उद्देश्यम्। अधिगमार्थं मूल्यांकनम् एतस्य उद्देश्यं किम्? एतस्य मूलम् उद्देश्यं भवति छात्राणाम् अन्तिमं परिणामः। योगात्मकमूल्यांकनं भवति, अर्थात् छात्राः किं जानाति किं न जानाति वा एतस्य उपरि कोऽपि महत्त्वं नास्ति, अपितु छात्राः परीक्षायां किं लिखति एतत् दृष्ट्या छात्राणां मूल्यांकनं क्रियते। प्रथमतः छात्रा लेखने यदि दक्षताः भवन्ति तर्हि तेषां कृते लेखनप्रक्रिया भवतु। यदि छात्राः प्रयोगकार्ये दक्षताः भवन्ति तर्हि तेषां कृते प्रयोगः भवतु, परन्तु एतत् न करणीयम्। एतत् न कृत्वा सः एकं परीक्षामाध्यमेन सर्वेषां कक्षानां छात्राणां मूल्यांकनं क्रियते। अतः एषा प्रक्रिया समीचीना प्रक्रियारूपेण न भवति। पुनश्च पश्यामः एषः समयः किम्? एषः समयः सत्रार्थ अन्ते भवति, अर्थात् अधिगमः अनन्तरं भवति। उदाहरणरूपेण सत्रार्थपरीक्षा, वार्षिकपरीक्षा इत्यादयः। इदानीं पश्यामः केन्द्रबिन्दु। अस्य मूल्यांकनस्य केन्द्रबिन्दुरूपेण शैक्षिकसंस्था, प्रशासन एवं च अध्यापकः भवति। इदानीं द्वितीयबिन्दु पश्यामः अधिगमस्य मूल्यांकनम्। एषः सक्रियप्रक्रिया वर्तते। अत्र छात्राणां स्वदक्षतायाः उपरि महत्त्वं दीयते। एकस्मिन् कक्षायां यदि केचन छात्राः लेखने दक्षताः भवन्ति, केचन छात्राः यदि प्रयोगकार्ये दक्षताः भवन्ति, केचन छात्राः यदि भाषणकार्ये दक्षताः भवन्ति, तेषां सर्वेषां कृते भिन्न भिन्न उपायः अवलम्बनं कृत्वा
तेषां मूल्याङ्कनं क्रियते। इदानीं तु केचन बिन्दुशः एतत् अपि पश्यामः। एतस्य अपि प्रथमबिन्दुः भवति उद्देश्य। अस्य उद्देश्य किम्? अस्य इत्युक्ते अधिगमस्य मूल्याङ्कनम्। एतस्य उद्देश्य किम्? एतस्य प्रथमम् उद्देश्यं भवति छात्राणां निर्माणं तथा देशस्य कृते सुनागरिकाणां निर्माणं। सुनागरिकाणां निर्माणे अध्यापकस्य भूमिका महत्त्वपूर्णं भवति। द्वितीयं भवति एषः प्रक्रिया छात्राणां स्वदक्षताया उपरि अतीव महत्त्वपूर्णं दीयते। यदा केचन छात्राः लेखनप्रक्रिया, केचन छात्राः भाषणप्रक्रिया, केचन छात्राः प्रयोगप्रक्रियायां यदि दक्षता भवन्ति चेत् तेषां सर्वेषां कृते भिन्नभिन्नप्रक्रियामाध्यमेन आकलनं क्रियते। यदा कक्षायाम् अध्यापनं चलति तस्मिन् समये एव अध्यापकः विभिन्नमाध्यमेन विभिन्नविधिमाध्यमेन छात्राणां मूल्याङ्कनं क्रियते स्म। एवं च तेषां परिवर्तनाय अवसरोऽपि दीयते स्म। यदि छात्राः केचन क्षेत्रे सहयोगः अपेक्षते चेत् अध्यापकः तस्मिन् क्षेत्रे तेषां सहयोगं कृत्वा तस्य छात्रस्य वर्धनाय अपि प्रोत्साहनं दीयते। इदानीं समयः। अस्य मूल्याङ्कनस्य समयः भवति यदा कक्षायाम् अध्यापनं चलति तस्मिन्नेव समये अस्य मूल्याङ्कनं भवति। कक्षायां छात्रः केचन सहयोगः अपेक्षते चेत् अध्यापकः सहयोगं कृत्वा तस्य त्रुटिः संशोधनम् अपि करोति। इदानीं तु केन्द्रबिन्दुः। अस्य मूल्याङ्कनस्य केन्द्रबिन्दुरूपेण छात्रः भवति। एवं च अत्र छात्राणां परिवर्तनाय अवसरः दीयते इति विरामः। धन्यवादः।